चकलं धनुषौ नासीरं किमतिनाति दिशनां तुलोलकान्तं नः तुलितदलते देवरवनं घनस्निग्धस्वक्षं चिकुरनिकुरं वं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्तस्मिन् मन्ये बलमदनवाटीलिटपिना तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्तोतः सरणिरिव सीमन्तसरणि वहन्ति सिन्दूरं प्रबलकबली भारतिमिरा विषामृन्दैर्बन्दी कृतमिव नवीनार्थकिरणम् अरालय स्वाभाव्यात् अलिकलभसश्रीविरलकै परितं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरेऽस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ मात्यन्ति स्मरदहन चक्षुर्मधुरिहः ललाटं लावण्य तुतिविमलमावादितवय विलीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विवर्य सन्न्यासात् उभयमपि सम्भूय च मितः सुधावेकस्यूति परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि कलीये नेत्राभ्यां मधुकररुचिभ्यां कृतगुणं धनुर्मन्ये सव्ये करतरुलीलमुरतिपदे प्रकोष्ठे मुष्टौ च सकलति विपुलान्तरमुमे